रक्षाकरं शिवकवचम्। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः
पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः
सदा मां सर्वतः पातु शठं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शठं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं
पादौ मे परिरक्षतु। अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः। उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्या परिरक्षतु। वामदेवः पश्चिमस्यां सदा मे परिरक्षतु। उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका। फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं। प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात्। पूजाकाले पठेदस्तु साधको दक्षिणे भुजे। देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं यस्तु शिरसि धारयेद्धि मानवः। करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः। स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां। राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः। सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन। शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत्। अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं। योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं। तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः। सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय। सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः। सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः। शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः। षडक्षरस्वरूपो मे वदनं च महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु। मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा। वटमूलसमासीनो दक्षिणामूर्तिरव्ययः। सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका। द्वाविंशानात्मको रुद्रः कुक्षौ मे परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः। उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा। दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्या परिरक्षतु। वामदेवः पश्चिमस्यां सदा मे परिरक्षतु।
उतरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी
अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे
तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं यूर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं यूर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं
प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः। शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा। वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शतं त्रिशद्वर्णरूपधृका। द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु। अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः। उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु। उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका। फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात्। पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः। कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः। स्वर्णपत्रे त्विमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः। सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका। यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं। योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं। प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति। श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः। शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे
वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शठं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रीपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः श्रीदेव्युवाच भगवन् देवदेवेश सर्वामनाय प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं प्रसादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देवं यदि स्नेहोऽस्ति सम्प्रति श्रीभगवानुवाच प्रसादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिच्छन्दः सदाशिवो देवता साधकाभीष्टसिद्ध्यर्थे विनियोगः प्रकीर्तितः शिरो मे सर्वदा पातु प्रसादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रीबीजात्मा आयुरक्षतु मे सदा वटमूलसमासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वतः पातु शठं त्रिशद्वर्णरूपधृका द्वाविंशानात्मको रुद्रः कुक्षो मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा
चिन्तामणिबीजरूपे सर्वनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु अमित्याख्यो महाबीज स्वरूपस्त्रिपुरान्तकः सदा मां रन्भूमौ तु रक्षतु त्रिदशाधिपः उधर्वमूर्धानमीशानो मम रक्षतु सर्वदा दक्षिणस्यां तत्पुरुषो अव्यानमे गिरिनायकः अघोराख्यो महादेवः पूर्वस्या परिरक्षतु वामदेवः पश्चिमस्यां सदा मे परिरक्षतु उत्तरस्यां सदा पातु सद्धुजातः स्वरूपधृका फलश्रुतिः इत्यरक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेदस्तु सोऽभीष्टफलमाप्नुयात् पूजाकाले पठेदस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं यस्तु शिरसि धारयेद्धि मानवः करस्थास्तस्य देवेशी अणिमाध्यष्टसिद्धयः स्वर्णपत्रे त्वीमां विद्यां शुक्लपट्टेन वेष्टितां राजतोदरसंवेष्टां कृत्वा च धारयेत्सुधिः सम्प्राप्य महतीं लक्ष्मी मन्त्रं च शिवरूपधृका यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्त्याय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानि स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं योर्चयेदगन्धपुष्पाधैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः। इति सर्वरक्षाकरं शिवकवचं सम्पूर्णम्।